శ్రీ గణపతి గాయత్రి మంత్రం. తలచిన కార్యమునందు విజయము చేకూరుటకు ఈ మంత్రం 108 సార్లు జపించవలెను. ఓం తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నోదంతి ప్రచోదయాత్. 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 ఓం తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నోదంతి
प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः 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 प्रचोदयात्।
ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय
पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय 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 विद्महे
वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय
ಪ್ರಚೋದಯಾತ್ ಧೀಮಹಿ ತನ್ನೋದಂತಿ ಪ್ರಚೋದಯಾತ್. ಓಂ ತತ್ಪುರುಷಾಯ ವಿದ್ಮಹೆ ವಕ್ರತುಂಡಾಯ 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 ಧೀಮಹಿ
तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि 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 तन्नोदन्ति हि
प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः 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 प्रचोदयात्।
ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तिः प्रचोदयात्।